सत्तम कृत्वा भूतो यथान्याहं यथाहं तेन संविदम् ऊभिष्टो कदाकांक्षी कर्तुभक्ष्य पार्थिवौ। राघवाच वाङ्मस्वामहं विश्वभिक्षामेकं वदस्व तद् दुःखाय यन्मे मनसा सुरक्षिताय तथां विना मम त्वं गतराजस्य राज्याय सुखिलेष्वपि जानतेऽपि यथागस्य किमेतन्मुनिसत्तम। अयं च निकृतः पुत्रे दारे वृत्तिस्तदोजिता स्वजनेन च सन्ते सूर्यते तप्यति एवमेकं तदाहं च दाप्य दुःखितौ दुष्टदोषे विभिषे मत्वा कृष्णमांसौ तदिगमेतन्वहायन्मो ज्ञानिनोरपि ममाश्रमवेकान्तस्य पूरिता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभाग याति चैव पृथक् पृथक् दिवाता केचिदात्र तथा परे केचिदिवा तथा रात्रे पाणिस्फुल्यदुष्टया ज्ञानिनो मनुजा सत्तं किन्तु ते नैके फलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादय ज्ञानं च मनुष्याणां गतिसां मृगपक्षिणां मनुष्याणां च तेषां तुल्यमनुपयायो ज्ञानोऽपि सति पश्येतां पतङ्गां वक्षुषु गणमोक्षादिदानोहा क्रीड्यमाना नदीषु मानुषा मानुव्याघ्र साभिलाषा पृथां पथे लोभात् बन्धुप्रकाराय ननु वेदां न पश्यति तथापि ममता वर्ते मोहगर्भे निपातिता महामाया प्रभावेन संसारकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पते महामाया ज्ञानामपि चेतां श्रीदेवी भगवती सा बलाया कृष्णमोहाय महामाया प्रियच्छति तया विशेष्यते विश्वं यस्य तच्चराचरं सहसा प्रसन्ना वरदा निगमपति मुक्तये सा विद्या परमा सनातनी संसार बंध हेतु च सैव सर्वेश्वरी। राजोवाच भगवान् काली सा देवी महामायेति अहं भवान् प्रवृत्ति गतमुत्पन्ना सा कर्मास्य किं दुजः यत्प्रभावात् सा देवी यत्स्वरूपाय रूपा तत्सर्वोऽभिच्छामि ततो ब्रह्मिणां। ऋषिरुवाच इत्येषा सर्वतं ततं तथापि सर्वतं बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्ने यदा लोके सा नित्या विधीयते योगनिद्रा यदा विष्णु जगते कार्यविकृते अस्थिरसे संभजत कल्पान्ते भगवान् प्रभो तदा सुरो घोरो विख्यातो मधुकैटभौ विष्णु कर्मलोकभूतो हन्तु मरं स्वानाभिकमलेषु सुप्रजमाभ्यापते दिष्टाकारो पशुतं जनार्दनं तुष्टाभियोगनिद्रा तामेकाग्रह स्थिता विभोनाथाय हरे हरे नृत्य विश्वेश्वरि जगद्धात्री संहारकारिणि निद्रां भगवते विष्णोर्तुलां तेजसा प्रभो। ब्रह्मवाच त्वं स्वाहा त्वं सदा त्वं हि बखटकारस्फुरात्मिका सुधातमक्षरे नित्ये तीर्णमात्रात्मकस्थिता अर्धमात्रा स्थिता नित्याय अनुचार्या विशेषता त्वमेव सत्या सावित्री त्वं देवी जननी परा त्वेत धार्यते विश्वं त्वेतं सृज्यते जगत् त्वेत पाल्यते देवी त्वमसं तेज सर्वदा विष्णु सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपां ते जगत्पुरुषे जगन्मये महाविद्या महामाया महामेधा महास्मृति महाभागवती महादी महासुरी प्रकृतिस्तत्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रे महारात्रि मोहरात्रिश्च दारुणा त्वं श्री सत्त्वमीश्वरी त्वं हीनस्त्वं बुद्धिबोधलक्षणा लज्जा पुष्टि सदा पुष्टि सत्त्वं शान्ति शान्तिरेव च खगनी शूलिनी घोरा गर्दनी शक्नि तथा शङ्करी चापनी मानव सुन्दरी प्रधायुधः त्वया सुमात्रा सुन्दरी परा परा परमा त्वमेव परमेश्वरी यत्किञ्चित् क्वचिदस्तु संसदाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं अस्तु यस्य तथा यया त्वया जगत्तष्टा जगत्पालयन्तु जगत् विष्णु शरीरग्रहणाग्रसान एव च कार्यतास्ते तस्वां कास्तो शक्तिमान् भवेत् स्वात्ममिदं प्रभावे स्वेदा देवी संस्कृता मोहयतो दुरादंसरापसरो मनुकैभौ प्रबोधं च जगत्स्वामिनि यथा मुच्यतो लघु बोधस्य कृतामस्य हन्तु मे तौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तां श्रीतद्रवेण विष्णोर्प्रबोधनार्थाय निहन्तुं मधुं कैटभौ नेत्रासनासिका बाहुजायेभ्यस्ततोरः निर्गम्य तस्तो ब्रह्मो व्यग्धजन्मः उतस्थौ स जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे तथा स्वदशेषतौ मधुकैटभौ दुरात्मनामतिवीर्यपराकर्मौ क्रोधरक्तेशरावन्तु ब्राह्मणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां भगवान् हरि पंचवर्षानि बाहुप्रहनो विभु तापदेवलो मन्तो महामाया विमोहितो उक्त। भक्तो वरस्मन्तो विरेतामिति केशवं श्रीभगवानुवाच भवेता मध्यमशुश्रूमं मध्यागुभावपि किमन्येन बलेन त्रयिताभिदेवं मम। ऋषिर्वाच विचिन्ताव्याङ्गति सदा सर्वमापोमयं जगत् विलोक्याङ्गनाभ्यागर्जितो भगवान् कमलेच्छन आवाङ्गहीन यत्रोऽपि शरीरेण परिप्लुता। ऋषिरुवाच इति त्वा भगवता शङ्खचक्रगदावता कृत्वा चक्रेण वैशिन्ये जघने शीलसीतयो एवमेषा समपर्णा ब्राह्मणा संस्तुता स्वयं प्रभावमस्या भूय शृणु वदामि ते। एवं दुर्गार्चनार्पणमस्तु प्रथमोत्सवः। Thank you.